परमात्मने नमः श्रीमद्भगवद्गीतामालामन्त्रस्य भगवान् वेदव्यास ऋषिः अनुष्टुप् छन्दः श्रीकृष्णः परमात्मा देवता अशोचानन्वशोचस्त्वम् प्रज्ञावादांश्च भाषसेति बीजम् सर्वधर्मान् परित्यज्य मामेकं शरणं व्रजयति शक्तिः अहम् त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा च इति कीलकम् अथ ध्यानम् ॐ पार्थाय प्रतिबोधिताम् भगवता नारायणेन स्वयम् व्यासेन ग्रथिताम् पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्बत्वामनुसन्दधामि भगवद्गीते भवद्वेषिणी नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्दायतपत्र नेत्र येन त्वया भारत तैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः प्रपन्नपारिजाताय तोत्रवेत्रैकपाणये य कृष्णाय गीतामृतदुहे नमः वसुदेवसुतं देवं कं चाणूरमर्धनं देवकी परमानन्दम् कृष्णं वन्दे जगद्गुरुं भीष्मद्रोणतटाजयद्रथ गान्धारनीलोत्पल शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुल अश्वत्थामविकर्णघोरमकर दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः पाराशरियवचः सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानकेसरं हरिकथा सम्बोधनाबोधितं लोके सज्जनषट्पदै रहराहः पेपीयमानं मुदा भूयाद्भारतपङ्कजं कलिमल प्रध्वंसिनः श्रेयसे मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् यम् ब्रह्मावरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सा मगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति योगिनो यस्यातं न सुरासुरगणा देवाय तस्मै नमः देवाय तस्मै नमः देवाय तस्मै नमः